रुचिरा प्रथमो भागः षष्ठ वर्गाय संस्कृत पाठ्यपुस्तकम् प्रवाचकः पाठकोपनाम राजीव नयनः षष्ठः पाठः समुद्रतटः एषः समुद्रतटः अत्र जनाः पर्यटनाय आगच्छन्ति केचन तरंगैः क्रीडन्ति केचन च नौकाभिः जलविहारं कुर्वन्ति तेषु केचन कंदुकेन क्रीडन्ति बालिकाः बालकाः च बालुकाभिः बालुकागृहं रचयन्ति मध्ये मध्ये तरंगाः बालुकागृहं प्रवाहयन्ति एषा क्रीडा प्रचलति एव समुद्रतटाः न केवलं पर्यटनस्थानानि अत्र मत्स्यजीविनः अपि स्वजीविकां चालयन्ति अस्माकं देशे बहवः समुद्रतटाः सन्ति एतेषु मुंबई गोवा कोच्चि कन्याकुमारी विशाखापत्तनम पुरी तटाः अतीव प्रसिद्धाः सन्ति गोवा तटः विदेशी पर्यटकेभ्यः समधिकं रोचते विशाखापत्तनम तटः वैदेशिक व्यापाराय प्रसिद्धः कोच्चि तटः नारिकेलफलेभ्यः ज्ञायते मुंबई नगरस्य जुहू तटे सर्वे जनाः स्वैरं विहरन्ति चेन्नई नगरस्य मेरिना तटः देशस्य सागर तटेषु दीर्घतमः भारतस्य तिस्रिषु दिशासु समुद्रतटाः सन्ति अस्माद् एव कारणात् भारतदेशः परायद्वीपः इति कथ्यते पूर्वदिशायां बंगोपसागरः दक्षिणदिशायां हिन्दमहासागरः पश्चिमदिशायां च अरबसागरः अस्ति एतेषां त्रयाणाम् अपि सागराणां संगमः कन्याकुमारीतटे भवति अत्र पूर्णिमायां चन्द्रोदयः सूर्यास्तं च युगपदेव द्रष्टुं शक्यते शब्दार्थः समुद्रतटः समुद्र का किनारा पर्यटनाय घूमने के लिए तरंगैः लहरों से के साथ नौकाभिः नौकाओं के द्वारा जलविहारं जलक्रीड़ा बालुकाभिः बालुओं से बालुकागृहं बालू का घर घरौंदा मध्ये मध्ये बीच बीच में प्रवाहयन्ति धो देते हैं बहा देते हैं प्रचलति एव चलती ही रहती है पर्यटन स्थानानि घूमने की जगह मत्स्यजीविनः मछुआरे स्वजीविकां अपनी जीविका को चालयन्ति चलाते हैं अतीव बहुत अधिक स्वैरं बेरोकटोक यथेच्छ विहरन्ति घूमते हैं टहलते हैं दीर्घतमः सबसे लंबा प्रायद्वीपः तीन तरफ जल से घिरा भूभाग संगमः मिलन युगपदेव एक ही साथ द्रष्टुं शक्यते देखा जा सकता है अभ्यासः उच्चारणं कुरुत तरंगैः मत्स्यजीविनः विदेशी पर्यटकेभ्यः संगमः तिस्रिषु वैदेशिक व्यापाराय प्रायद्वीपः बंगोपसागरः चंद्रोदयः